हरि ओम् नमः सर्वेभ्यः। भाषापाकः द्वितीयः इत्यस्य अद्य 19 पाठः। येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। कारकप्रकरणम् अधीयमानम् अस्ति। 4 लेखाः अवशिष्टाः। अद्य एतेषाम् अध्ययनं कृत्वा अस्य प्रकरणस्य समापनं कुर्मः। भाषापाकः द्वितीयः इत्यस्मिन् पुस्तके विद्यमानः 32अधिकशततमः 33अधिकशततमः च पाठः। एतयोः द्वयोः अपि पाठयोः मिलित्वा एकस्यैव शब्दस्य एकस्मिन् वाक्ये द्वयोः कारकयोः साहाय्येन निर्देशः भवितुं शक्नोति चेत् कथं प्रयोगः करणीयः इत्यस्मिन् विषये किञ्चित् विवेचनं कृतम् अस्ति। यत्र वाक्ये द्वौ धातू स्तः, बहूनि वाक्यानि अस्माभिः एतादृशानि दृश्यन्ते। एकं रूपं कृदन्तरूपमस्ति, तत्र भिन्नः धातुः। अपरं रूपं तिङन्तरूपम् अस्ति, तत्र अपरः धातुः। एतादृशं वाक्ये यत्र द्वौ धातू विद्येते तत्र एकस्यैव शब्दस्य प्रत्येकं धातोः सन्दर्भे भिन्नरूपेण कारकत्वं सम्भवति। उदाहरणं पश्यामः। माता पुत्रम् आह्वयति। अस्मिन् वाक्ये भे इति धातोः सम्बन्धि कर्मकारकं पुत्र इति शब्दे विद्यते। पुत्र शब्दस्य भे धातु निरूपितं कर्मकारकं विद्यते इति वदामः। अन्यदेकं वाक्यं माता पुत्राय मोदकं ददाति। अत्र अस्मिन् वाक्ये पुत्र इत्यस्यैव शब्दस्य दा धातु निरूपितं ददाति इति सम्बन्धि सम्प्रदानकारकं तत्र विद्यते। अनेन प्रकारेण अत्र प्रथमे वाक्ये पुत्र शब्दस्य कर्मकारकम् आ उपसर्गपूर्वकः भे धातुः, द्वितीये वाक्ये पुत्र शब्दस्यैव सम्प्रदानकारके प्रयोगः तत्र दा इति धातुः। इदानीं द्वयोः वाक्ययोः यदा एकत्रीकरणं क्रियते, माता पुत्रम् आहूय पुत्राय मोदकं ददाति, तत्र एकः एव शब्दः पुत्र इति एकस्याः क्रियायाः कृते कर्मरूपेण अपरस्याः क्रियायाः कृते च सम्प्रदानरूपेण तत्र विधीयते। अस्यां स्थितौ यद्यपि माता पुत्रम् आहूय पुत्राय मोदकं ददाति इति वाक्यं भवितुम् अर्हति, तथापि तादृशः प्रयोगः भाषायां न दृश्यते। अपितु एतादृशेषु स्थलेषु केवलम् एकस्यैव कारकस्य प्रत्यक्षरूपेण प्रयोगः सम्भवति, अपरस्य कारकस्य अध्याहारः करणीयः। कः अर्थः? अत्र पुत्रम् इति आ उपसर्गपूर्वकस्य भेधातोः यत् कर्मकारकत्वं, तस्य यदि वाक्ये प्रयोगं कुर्मः तर्हि माता पुत्रम् आहूय मोदकं ददाति इति वाक्यं सिद्ध्यति। अत्र किमस्ति? द्वयोः अपि धात्वोः प्रयोगः अवश्यमस्ति, परन्तु पुत्रशब्दस्य विषये तु केवलं पुत्रम् इति कर्मपदस्यैव प्रयोगः क्रियते। पुत्रशब्दस्य अत्र कर्मत्वेन उपादानं कृतमस्ति इति ब्रूमः। अत्र पुत्रम् इति शब्दः तत्र साक्षात् वाक्ये प्रयुज्यते, अतः अस्य शब्दस्य अत्र शाब्दः अन्वयः फिजिकली प्रेजेंट इन द सेंटेंस इति वैयाकरणैः उच्यते। अत्र पुत्राय इति अपि अस्ति। माता पुत्रम् आहूय मोदकं ददाति इत्युक्ते कस्मै मोदकं ददाति? पुत्राय मोदकं ददाति इति अर्थः तत्र अवश्यमस्ति, परन्तु पुत्राय इति शब्दः तत्र स्पष्टरूपेण न प्रयुज्यते। अतः पुत्रशब्दस्य सम्प्रदानत्वेन अत्र अध्याहारः एजम्पशन भवति। अतः अत्र तस्य
केवलम् आर्थः अन्वयः क्रियते। आर्थः इत्युक्ते तस्य अर्थः तत्र अवश्यं विद्यते, परन्तु तादृशः शब्दः तत्र नास्ति। माता पुत्रम् आहूय पुत्राय मोदकं ददाति इत्येव अर्थः, परन्तु पुत्राय इति शब्दस्य प्रयोगः न भवति। द्वयोः वाक्ययोः एकत्रीकरणं यदा क्रियते तदा एकस्यैव कारकस्य प्रत्यक्षरूपेण प्रयोगः भवति। अतः माता पुत्रम् आहूय अत्र कर्मत्वेन उपादानम्, उपादानम् इत्युक्ते प्रत्यक्षरूपेण तस्य उपस्थितिः प्रयोगः, तस्य शाब्दः अन्वयः, पुत्राय इत्यस्य तु आर्थः अन्वयः। भिन्नरूपेण अपि कर्तुं शक्यते। माता आहूय पुत्राय मोदकं ददाति इति अपि समीचीनं वाक्यम्। So there is no hard and fast rule that you have to use one particular karaka as the shabda and other one as the artha. कस्यापि एकस्य कारकस्य प्रत्यक्षरूपेण उपयोगः। अतः माता आहूय पुत्राय मोदकं ददाति इत्यत्र पुत्रशब्दस्य सम्प्रदानत्वेन उपादानं प्रत्यक्षः प्रयोगः, शाब्दः अन्वयः, पुत्रशब्दस्य कर्मत्वेन उपस्थितिः अस्ति, परन्तु केवलम् आर्थः अन्वयः, तत्र तादृशः अध्याहारः क्रियते। माता पुत्रम् आहूय पुत्राय मोदकं ददाति इत्याशयः। उभयथा अत्र वाक्यप्रयोगः साधु, वस्तुतस्तु तत्र तृतीयः प्रकारः अपि विद्यते। माता पुत्रम् आहूय पुत्राय मोदकं ददाति, एतदपि कर्तुं शक्यते, परन्तु तादृशाः प्रयोगाः न दृश्यन्ते, न श्रूयन्ते। अतः केवलम् एकस्यैव तत्र उपादानम्, अपरस्य च अध्याहारः, अनेन प्रकारेण अत्र वाक्यनिर्माणं भवति। कस्य उपादानं करणीयं, कस्य अध्याहारः करणीयः, एतत्तु विवक्षाम् अनुसरति। अन्यानि अपि कानिचन एतादृशानि एव उदाहरणानि वक्तुं शक्नुमः। सः गृहं निर्मितवान्, सः गृहे वसति। तत्र किमस्ति? निर्मितवान् इत्यस्य कर्मपदं गृहम् इति, वस इत्यस्य अधिकरणरूपेण गृहे इति प्रयुज्यते। अतः अत्र सः गृहं निर्माय वसति इति उक्त्वा निर् उपसर्गपूर्वकस्य मा धातोः कर्मपदस्य तत्र शाब्दः अन्वयः, प्रत्यक्षरूपेण उपस्थितिः, वस धातोः अधिकरणं गृहे, तस्य आर्थः अन्वयः। भिन्नरूपेण अपि सः निर्माय गृहे वसति. This may not be as popularly used as the other one, but this has been certified as an appropriate prayoga. So सः निर्माय गृहे वसति इत्युक्ते गृहं निर्माय गृहे वसति इत्येव अर्थः। अत्र अधिकरणपदस्य शाब्दः अन्वयः, कर्मपदस्य आर्थः अन्वयः। किञ्चित् अन्यद् उदाहरणं पश्यामः। एकं वाक्यं कर्तरिप्रयोगे, अपरं वाक्यं कर्मणि प्रयोगे। ओदनं पचति, ओदनः भुज्यते इत्यत्रापि उभयोः एकत्रीकरणं कृत्वा ओदनं पक्त्वा भुज्यते। पच इति धातोः कर्मपदं, तस्य शाब्दः अन्वयः। Now understand this point. उभयत्र अपि कर्मपदमेव अस्ति। ओदनं पचति इत्यत्र ओदनम् इति कर्मपदम्, ओदनः भुज्यते इत्यत्रापि ओदनः इत्येव कर्मपदं, कर्मणि प्रयोगे तस्य प्रथमा अस्ति। अतः अत्र एकः एव शब्दः एकस्मिन् एव कारके द्वाभ्यां धातुभ्यां सह अन्वेति। तत्र एकस्मिन् प्रयोगे तस्य द्वितीया विभक्तिः, पच इत्यस्य प्रयोगे तस्य द्वितीया विभक्तिः, भुज इत्यस्य प्रयोगे तस्य प्रथमा विभक्तिः। अत्रापि तादृशम् एव कर्तुं शक्यते। ओदनं पक्त्वा भुज्यते इत्यत्र पच धातोः कर्मकारकम् ओदनं, तस्य शाब्दः अन्वयः, भुज धातोः कर्मपदम् ओदनः, तस्य अर्थः अन्वयः। ओदनं पक्त्वा ओदनः भुज्यते इति सम्पूर्णं वाक्यम्। विरुद्धम् अपि कर्तुं शक्यं। पक्त्वा ओदनः भुज्यते, कः अर्थः? ओदनं पक्त्वा ओदनः भुज्यते इत्येव अर्थः। अयमपि साधुप्रयोगः। भुज इति धातोः कर्मपदस्य इत्युक्ते ओदनः इत्यस्य शाब्दः अन्वयः, पच इति धातोः कर्मपदस्य इत्युक्ते ओदनम् इत्यस्य अर्थः अन्वयः। अनेन प्रकारेण यत्र एकस्मिन् वाक्ये द्वौ धातु
प्रत्येकं धातोः विषये एकस्यैव शब्दस्य द वर्ड हैज टू बी कॉमन, एकस्यैव शब्दस्य भिन्नं कारकं, तत्र एकस्य कारकस्य अध्याहारः अपरस्य कारकस्य उपादानं, कस्य अध्याहारः कस्य उपादानम् इति तु वक्तुः विवक्षाम् अनुसरति इति सर्वः अत्र आशयः। परन्तु अस्मिन् सन्दर्भे कुत्रचित् वैयाकरणानां मतानि भिद्यन्ते। केचन वैयाकरणाः, टू बी वेरी स्पेसिफिक, भर्तृहरि इन हिज वाक्यपदीयम्, भर्तृहरिः किं वदति? एतादृशः यत्र एकस्यैव शब्दस्य भिन्नयोः कारकयोः आधारेण एकस्मिन्नेव वाक्ये भिन्नयोः धात्वोः सन्दर्भे प्रयोगः भवति, तत्र यः मुख्यः धातुः तस्य कारकस्य शाब्दः अन्वयः करणीयः इति भर्तृहरेः तत्र वचनम् अस्ति। पश्यामः, तत्र वाक्यपदीये पदकाण्डे सः किं स्पष्टीकरोति? प्रधानेतरयोः यत्र, प्रधान and इतर, so two धातुस, प्रधान इतरयोः यत्र द्रव्यस्य क्रिययोः पृथक्, द्रव्यस्य one and a single object like odana or like say गृहं, द्वयोः पृथक् क्रिययोः आधारेण अन्वयः। So pradhana kriya, there will be an anvaya of a different karaka. Itara kriya, the gauna kriya, there will be an anvaya with a different karaka. Tatra pradhanam anurudhyate. Pradhana vishaya shaktihi pratyayena abhidhiyate. Whatever karaka has to be associated with the pradhana kriya, that has to actually get the pratyaya and it should be present in the sentence. The other can be considered as an assumption, as an adhyahara. अतः एकस्मिन् एव द्रव्ये, ओदन इत्यस्मिन् एव द्रव्ये उभय शक्ति प्रसंगे, shakti means karakatva over here. So in one case there is a karma karakatva associated with pacha, in other case there is a karma karakatva associated with bhuja. एकस्मिन् एव द्रव्ये उभय शक्ति प्रसंगे प्राधान्येनैव व्यपदेशः, व्यपदेश मीन्स मुख्यः व्यवहारः। अतः मुख्यः व्यवहारः इत्युक्ते वाक्ये प्रत्यक्ष रूपेण प्रयोगः कस्य भवति? तर्हि मुख्यक्रियायाः, प्रधानक्रियायाः यत् कारकं तस्य मुख्यरूपेण प्रयोगः भवति। वाक्ये विद्यमानायाः प्रधानक्रियायाः एव कारकं शाब्दरूपेण प्रयोक्तव्यम्, अप्रधानक्रियायाः कारकस्य केवलम् अध्याहारः करणीयः इति पक्षः भर्तृहरिणा वाक्यपदीये उपस्थापितः अस्ति। अस्मिन् पक्षे ओदनं पक्त्वा भुज्यते इति वक्तुं न शक्यते। इफ यू सी ऑन द प्रीवियस स्लाइड, उभयथा अस्माभिः साधुत्वं स्वीकृतम् अस्ति, सो दिस इज द फाइनल सिद्धांत। परन्तु तत्र भर्तृहरेः मतं किम् इति चेत्, मुख्या क्रिया भुज्यते तस्य कारकं ओदनः इति तन्निर्दिष्टकः शब्दः, तस्य तत्र प्रत्यक्षरूपेण प्रयोगः भवेत्। अतः भर्तृहरेः मतेन ओदनं पक्त्वा भुज्यते इति असाधु प्रयोगः। किमर्थं? भुज्यते इत्यस्य कर्मपदम् ओदनः इति तत्र नैव विद्यते। तस्य मतेन पक्त्वा ओदनः भुज्यते इत्येव साधु प्रयोगः। अतः भर्तृहरेः पक्षे ओदनं पक्त्वा भुज्यते इति न वक्तव्यम्, पक्त्वा ओदनः भुज्यते इत्येव वक्तव्यम्। अयं तु केवलम् एकः एव पक्षः अस्ति, तत्र सिद्धान्तरूपेण तु यत् मया पूर्वमुक्तं तदेव स्वीक्रियते। किमर्थमिति चेत् भट्टोजिदीक्षितेन प्रौढमनोरमायाम् एतयोः द्वयोः अपि कारिकयोः तत्र निर्देशं कृत्वा तेषां तयोः विषये चिन्तनं कृतम् अस्ति। भट्टोजिदीक्षितः प्रौढमनोरमायाम् एतयोः द्वयोः अपि कारिकयोः प्रधानेतरयो यत्र द्रव्यस्य क्रिययोः पृथक् शक्तिर्गुणाश्रया तत्र प्रधानमनुरुध्यते, प्रधानविषया शक्तिः प्रत्येनाभिधीयते, यदा गुणे तदा तद्वद् अनुक्तापि प्रतीयते।
These two karikas from the Vakyapadiyam, you are not expected to know the detailed meaning of these karikas, just the basic meaning which I have already explained. So these two karikas एतयोः भट्टोजी दीक्षितेन प्रौढमनोरमायां कर्मणद्वितीया इत्यस्य सूत्रस्य व्याख्यानप्रसङ्गे निर्देशं कृत्वा तत्र भर्तृहरेः पक्षस्य उपस्थापनं कृतमस्ति। तदनन्तरं भाष्यकारस्य किं चिन्तनम् इत्यस्मिन् विषये कश्चन ऊहः तेन क्रियते। पश्यामः, सः किं वदति, अत एव इत्युक्ते भर्तृहरेः मतेन पक्त्वा ओदनः भुज्यते इत्यत्र भुजि प्रत्ययेन अभिहिते प्रथमा एव पचेः अप्राधान्यात्। पच धातोः तत्र प्राधान्यं नास्ति, भुज इति धातोः प्राधान्यमस्ति। किमर्थम् इति चेत् तिङन्तस्यैव प्राधान्यं कृदन्तस्य अपेक्षया तिङन्तः प्रधानः इति उच्यते। अतः तत्र पचेः अप्राधान्यात् पक्त्वा इत्यस्य अप्राधान्यम्, अतः भुज इत्यस्य कर्मपदम् ओदनः तस्य प्रथमा विभक्तिः तत्र प्रयुज्यते। वस्तुतस्तु paktva bhujyate, if you just take the verbs without taking either of the karakas, so you keep both the karakas aside and just take the verbs paktva bhujyate ityadau कर्मणः पचि भुजिभ्याम न युगपत् शाब्दः अन्वयः किंतु अन्यतरेण शाब्दः अपरेण अर्थः. So what he says over here is when you have paktva bhujyate, the same karma pada odana cannot simultaneously undergo an anvaya with both of them, because you are going to use only one of them. So it will have a direct shabda anvaya with one of them and artha anvaya with another of them. तत्र एकस्य प्रयोगे द्वितीया विभक्ति. So if you say paktva, it should be odanam paktva. If you say bhujyate, you say odanah bhujyate. तत्र एकस्य प्रयोगे प्रथमा विभक्ति, अपरस्य प्रयोगे द्वितीया विभक्ति. So he says तत्र च प्रथमा द्वितीये व्यवस्थिते एव तद्यथा paktva bhujyate odanah. So that is the prathama vibhakti being used because there is a direct shabda anvaya with bhujyate. Kim paktva arthat odanam. So then that is the artha anvaya. Odanam is not directly present, but it is being inferred. Reverse way. Yada tu odanam paktva bhujyate. When you do the reverse ordering, which is actually not allowed by Bhartruhari, but it is being accepted by the Bhashya, so he is giving it as a siddhanta. When you do a reverse ordering, odanam paktva bhujyate, tada bhujyate ityatra artha अर्थात ओदन इति गम्यते. सो भुज्यते इत्यस्य कर्मपदम ओदनः तस्य तत्र आर्थः अन्वयः that can be guessed out ऊहेन तस्य निर्णयः भवति. एवं च विवक्षा भेदेन. So that is the final conclusion. It all depends on your intention. Even if Bhartruhari says that one way is correct and other way is wrong, eventually it depends on your vivaksha. Vivaksha भेदेन अन्यानि अपि कानिचन उदाहरणानि तेन तत्र दत्तानि सन्ति. हरिः पूजयितुं शक्यते, हरिं पूजयितुं शक्यते. Both the types of statements are acceptable. हरिः पूजयितुं शक्यते, अत्र शक धातोः शाब्दः अन्वयः, पूज धातोः आर्थः अन्वयः. हरिः शक्यते, again hari is the karma pada which goes in the prathama vibhakti. So harihi shakyate, shakyate shak dhatoh tatra shabdah अन्वयः अस्ति. पूजयितुम् इत्यस्य अर्थः अन्वयः हरिं पूजयितुम् इति वक्तव्यम्. हरिं पूजयितुं शक्यते इत्यत्र पूज धातोः कर्मपदं हरि तस्य शाब्दः अन्वयः, शक्यते इत्यस्य अर्थः अन्वयः. उभयथा साधु. That's exactly what he writes in the last line. एवं च विवक्षावेद भेदेन पूजयितुं शक्यते हरिः, हरिं वा पूजयितुम् इति उभयं साधु इति तस्य आशयः. अतः अस्माभिः अपि ग्रन्थं पठितुं शक्यते, ग्रन्थः पठितुं शक्यते. This confusion, I'm sure many of you probably have this confusion at some level. I mean, I'm not even sure some of you know that such a confusion can exist. Is that in presence of a shaka dhatu and a tumun,
should we use the dvitiya vibhakti or the prathama vibhakti, specifically in the karmani form? Tena shalam gantum shakyate or tena shala gantum shakyate. Both of these forms are actually correct. That is exactly what is written over here. So grantham pathitum shakyate, granthaha pathitum shakyate, adayah prayogaha api sadhu eva jniyah. किमर्थं भट्टोजी दीक्षितेन एतादृशमुक्तम्? कैयटेन अपि एतादृशः प्रयोगः कृतः अस्ति, क्षुधं प्रतिहन्तुं शक्यम्. सो अत्रापि क्षुधम् इति द्वितीयान्तं पदं प्रतिहन्तुम् इत्यनेन सह तस् अन्वेति, तस्य अन्वयः तत्र वर्तते. क्षुध इत्यस्य यदि शक्यम् इत्यनेन सह अन्वयः स्यात् तर्हि तत्र तस्य प्रथमा विभक्तिः भवेत्, क्षुत् शक्यम् इति तत्र प्रयोगः भवेत्. अतः अस्मिन् प्रयोगे क्षुधं प्रतिहन्तुं शक्यम् अस्मिन् प्रयोगे कैयटेन अप्रधानक्रियायाः इत्युक्ते हन इत्यस्य कर्मपदस्य शाब्दः अन्वयः कृतः अस्ति. क्षुधम् इति शब्दः तत्र विशेषरूपेण विद्यते. एतादृशान् भिन्नान् प्रयोगान् दृष्ट्वा एव भट्टोजी दीक्षितेन अत्र उभयथा प्रयोगसाधुत्वं वर्तते इति निर्णयरूपेण स्वीकृतम् अस्ति. अनेन प्रकारेण यत्र द्वौ धातु प्रत्येकं धातोः सन्दर्भे एकस्यैव द्रव्यस्य भिन्नं कारकं, तत्र एकस्य कारकस्य शाब्दः अन्वयः अपरस्य च आर्थः अन्वयः, कस्य शाब्दः कस्य आर्थः इति तु विवक्षाधीनम् इति सर्वम् अत्र अस्मिन् पाठे निरूपितम् अस्ति. अत्रैव भवतां पुस्तके विद्यमानस्य 32अधिकशततमस्य 33अधिकशततमस्य च पाठस्य अध्ययनं समाप्तम्. भाषापाकः द्वितीयः इत्यस्मिन् पुस्तके विद्यमानः 63अधिकशततमः पाठः प्रयोजके अर्थे शुद्ध धातोः प्रयोगः कुत्र साधुत्वं प्राप्नोति इत्यस्मिन् विषये किञ्चित् चिन्तनम् अत्र कारयति. तत्र आदौ द्वौ प्रश्नौ पुस्तके लेखे तत्र दत्तौ स्तः. प्रथमः प्रश्नः तत्र कश्चन देवदत्तः अस्ति, सः किं करोति? सञ्चितेन ऋणरूपेण आनीतेन वा धनेन. So some money he has saved, he takes some other money from the bank as the loan. So he collects some money and then he builds a house. So ऋणरूपेण आनीतेन धनेन सञ्चितेन वा धनेन गृहनिर्माणं कारयति. इदानीं तत्र गृहस्य स्वामित्वं देवदत्तस्य, तस्य निर्माणे धनादिकं सर्वं देवदत्तेन दत्तं. तथापि प्रत्यक्ष निर्माण कार्यं केन कृतम् इति चेत् तत्र भृत्याः आसन्, कर्मकराः आसन्, तैः प्रत्यक्षं निर्माणं कृतं. देवदत्त himself never even touched one brick or one round of paint or anything. So देवदत्तेन स्वयं तु एकापि इष्टिका तत्र नैव योजिता. तर्हि तत्र देवदत्तः धनेन गृहं निर्मितवान् इति प्रयोगः करणीयः, उत देवदत्तः धनेन गृहं निर्मापितवान् इति प्रयोगः करणीयः. निर्मितवान् इत्यस्य कः कर्ता? भृत्याः, कर्मकराः इति तस्य कर्तृत्वरूपेण स्वीक्रियन्ते, नो चेत् देवदत्तः स्वयमेव तस्य कर्तृरूपेण स्वीक्रियते इति अत्र प्रश्नः. अस्मिन्नेव सन्दर्भे द्वितीयम् एकम् उदाहरणं, नो चेत् कश्चन अन्यः प्रश्नः. अयं द्वितीयः प्रश्नः साक्षात् भाष्ये उक्तः अस्ति. कश्चन देवदत्तः पञ्चानां हलानां साहाय्येन कृषिकार्यं करोति. तत्र वस्तुतः देवदत्तः एकस्मिन् एव स्थले याने उपविष्टः. So he has this truck and so on, and then there are those hull attached to the truck which are actually doing the action. Devadatta is sitting in one place. Maybe he also has a driver who is running the truck, for example. So Devadatta ekasmin eva sthale upavishtah. Vilekhanadikam karyam, the karshana and the other stuff, प्रत्यक्ष रूपेण हलेन कृतम.
देवदत्तेन न कृतम्। तर्हि अत्र सः एव प्रश्नः, देवदत्तः हलैः कृषिं करोति उत देवदत्तः हलैः कृषिं कारयति इत्युक्ते, यद्यपि तत्र प्रेरणा देवदत्तस्य अस्ति, unless devadatta directs this, the action is not going to happen, but the actual action is not done by devadatta. तर्हि तत्र देवदत्तः धनेन गृहं निर्मितवान् इति प्रयोगः साधु वा, देवदत्तः हलैः कृषिं कृतवान् इति प्रयोगः साधु वा इति अत्र प्रश्नः। अस्मिन् सन्दर्भे भाष्ये किमुक्तमस्ति इति चेत्, कृष इति धातोः विलेखनं, विलेखन प्रेरणं, विलेखन उपकारकरणं, विलेखन विषये प्रतिविधानकरणम् इत्यादयः भिन्नाः अर्थाः भवितुम् अर्हन्ति. So vilekhanam means actually plowing the soil. So actual act of plowing or directing that, or say uh, providing some help towards that, or say uh, plotting out a plan of how to do all these things, ityadayah bhinnaha arthaha santi. Simple example in day to day world today is that if there is a small bug in, say, program by Google or something, say there is a small bug in Google search, directly the CEO of that company gets called. Now the CEO is directly not responsible for that bug or for that issue or whatever, but the ownership lies to him. So in the exactly the same way, atra krusha iti dhatoho केवलं विलेखनम् इति अर्थः नास्ति, विलेखन प्रेरणं, विलेखनोपकारणं, विलेखन विषये प्रतिविधानकरणं. So all the execution and planning related to that particular final plowing action इत्यादयः भिन्नाः अर्थाः सन्ति. अतः यत्र देवदत्तः स्वयमेव कृषति तत्र देवदत्तः हलेन कृषति इति प्रयोगः, यत्र भृत्याः कृषन्ति तत्रापि तस्य प्रेरणं देवदत्तेन क्रियते, उपकारकरणं देवदत्तेन क्रियते, अतः तत्रापि देवदत्तः हलेन कृषति इति प्रयोगः, यत्र तस्य अंशभागिनः पार्टनर्स इन दैट लैंड ते कृषन्ति तत्रापि देवदत्तः हलेन कृषति इति प्रयोगः, एतेषु सर्वेषु अपि स्थलेषु देवदत्तः हलेन कृषति इत्येव प्रयोगः साधुत्वं संगच्छते. परन्तु there is a small asterisk, conditions apply over there. परन्तु तत्र किंचन उपपदम अवश्यम भवेत्. Upapadam means this halena kind of thing, or in the previous example, this dhanena kind of thing. So that kind of karana or some other upapada that must be specifically present in such sentences. Only then these sentences make sense. So if you just say Devadattaha Krushati, it must mean the direct meaning that Devadatta is actually doing the action of plowing or actually dealing with the soil. But when you have this additional upapada, Devadattaha halena krushati, Devadattaha dhanena gruham nirmati, tatra ete अन्ये अर्थाः अपि तत्र समाविष्टाः सन्ति. अयं विषयः तत्र हेतुमति च इत्यत्र भाष्ये प्रदीपे कैयटेन निर्दिष्टः अस्ति. भाष्यमपि पश्यामः. So he starts with a vartika. He says, Ekante tushnim asinaha. That Devadatta. So this is the Purva Paksha. That Devadatta who is sitting at one place, Ekante tushnim asinaha, uchate panchabhi halaihi krushati. You say he is sitting on one place and immediately he say he is doing the farming with 5 halas. तत्र किं भवितव्यं, पञ्चभिः हलैः कर्षयति इति भवेत् इति पूर्वपक्षः. तस्य भाष्यकारेण दत्तम् उत्तरं किं, नानाक्रियाणां कृष्यर्थत्वात्. नानाः क्रियाः कृषेः अर्थाः न अवश्यं कृषतीः विलेखन एव वर्तते. Only taking the actual plow in the hand and doing the dealing with the soil does not necessarily constitute whole of the krushyartha, but other like managing, dealing, signing, planning are all also included over there. न अवश्यम कुशतीः विलेखने एव वर्तते, किम तरहि प्रतिविधाने अपि वर्तते.
We'll ignore the next part, it's not there in your book. Let's jump to the Pradeepa. So Pradeepa अस्मिन् सन्दर्भे प्रदीपे कैयटेन किमुक्तमस्ति, अनेकार्थत्वात् धातूनां कृषिः एव प्रयोजकव्यापारे तत्समर्थाचरणलक्षणे वर्तते. Even there is a when there is a prayojaka vyapara, it's eventually krushati as the whole meaning. But when धातुना एव च उपपद सहितेन तस्य अर्थस्य प्रकाशितत्वात् निज भावः. So technically a niche is needed. We are not saying the niche is not needed, but the requirement of that niche becomes degenerate because there is an extra upapada like halena or like dhanena. अतः यत्र हल नो चेत् धन इत्येतादृशस्य साधनस्य उपपदस्य स्पष्टः निर्देशः, तत्र णिजन्त becomes that particular pratyaya becomes useless, becomes degenerate, becomes no more necessary. अतः तत्र शुद्ध धातोः अपि प्रयोजके अर्थे प्रयोगः अवश्यं साधुत्वं प्राप्नोति. अतएव देवदत्तः धनेन गृहं निर्मितवान् इति प्रयोगः साधु. अत्र निर्माण, निर्माण प्रेरण, निर्माण प्रतिविधान एंड सो ऑन सर्वेपि अर्थाः शुद्ध धातुना एव निर्दिष्टाः सन्ति इति वक्त्वा अत्र वाक्य संगतिः क्रियते. यत्र तादृशम् उपपदं नास्ति, नो चेत् यत्र विशिष्ट रूपेण पृथक् कर्तृपदस्यैव विवक्षा वर्तते. If you actually want to say that the Bhrutyas have done the work and Devadatta has given the money, so if your vivaksha is to talk about these two things separately, then हलाः कृषन्ति देवदत्तः कर्षयति, भृत्याः गृहं निर्मितवन्तः देवदत्तः गृहं निर्मापितवान् इति प्रयोगः तु अवश्यं करणीयः. अतः एतादृशं प्रयोगं कर्तुम् अस्माकं विवक्षा वर्तते चेत्, तादृशः अर्थः अस्माभिः वक्तुमिष्यते चेत् अवश्यम् एतादृशः कृषन्ति वर्सेस् कर्षयन्ति भिन्नरूपेण प्रयोगः करणीयः. परन्तु यदि तत्र वाक्ये साधनस्य उपपदस्य निर्देशः अस्ति, तर्हि शुद्धधातुना अपि अनेके अर्थाः तत्र स्पष्टीभवन्ति. प्रयोजकः अर्थः अपि तत्र स्पष्टीभवति. प्रतिविधानं, प्रेरणम् एतादृशाः मूलक्रियायाः अनुषङ्गेन अन्ये अर्थाः अपि तत्र भवितुम् अर्हन्ति. अस्मिन् स्थले शुद्धधातोः प्रयोगः अपि तत्र साधुत्वं प्राप्नोति. अतः देवदत्तः धनेन गृहं निर्मितवान्, देवदत्तः हलेन कृषति, एतादृशः प्रयोगः अवश्यं साधुत्वं प्राप्नुवन्ति. अत्रैव भवतां पुस्तके विद्यमानस्य 3सप्तत्यधिकशततमस्य पाठस्य अध्ययनं समाप्तम्. भाषापाकः द्वितीयः इत्यस्मिन् पुस्तके विद्यमानः 150अधिकशततमः पाठः प्रति इति अव्ययस्य वाक्ये कथं प्रयोगः भवति तस्मिन् विषये कानिचन उदाहरणानि, कांश्चन नियमान् तत्र स्पष्टीकरोति. तत्र वाक्ये प्रति इति शब्दस्य प्रामुख्येन त्रिभिः प्रकारैः प्रयोगः भवति. You can use the word prati in three different senses. Most of you will know all these, but let's understand a little bit of shastra behind it. तत्र सर्वप्रथम अस्ति उपसर्ग योगेण प्रतिवदति, से प्रतिगच्छति और से प्रतिभाति. धातूनां योगे उपसर्ग रूपेण प्रति इत्यस्य प्रयोगः भवति. व्याख्यानेषु कौमुद्यां दत्तम् उदाहरणं बुभुक्षितं न किंचित् प्रतिभाति. If you are hungry, your brain will stop working. Nothing is more attractive to you than the food. बुभुक्षितं न किंचित् प्रतिभाति. अत्र कर्मणि द्वितीया इत्यस्मिन् सूत्रे एकं वार्तिकं विद्यते.
अभितः परितः समया निकषाः प्रतियोगेषु च दृश्यते इत्यस्मिन् वार्तिके विद्यमानेन प्रति इति शब्दस्य उपस्थित्याः सामर्थ्येन अत्र द्वितीया विभक्तिः भवति। अतः बुभुक्षितं प्रतिभाति इति प्रयोगः क्रियते। अस्मिन्नेव सन्दर्भे उपान्वद्ध्याङ्वसः इत्यत्र तत्त्वबोधिन्यां किं स्पष्टीकृतमस्ति? अयं प्रतिशब्दः क्रियाविशेषकत्वात् उपसर्गः. So this particular vartika, whatever prati word is there in this vartika, and the examples that you see, prati vadati, prati gacchati, prati bhati, and so on, एतेषु सर्वेषु उदाहरणेषु प्रति इत्यस्य उपसर्गरूपेण प्रयोगः भवति, तस्य क्रियया सह अन्वयः अस्ति, तस्य योगे अत्र द्वितीया विभक्तिः दृश्यते इति अत्र तत्त्वबोधिन्यां निर्देशः कृतः अस्ति। द्वितीया पद्धतिः तत्र प्रति इत्यस्य शब्दस्य कर्मप्रवचनीयरूपेण अपि प्रयोगः सम्भवति। पूर्वमपि मया एकस्मिन् स्थले उक्तं कर्म प्रवचनीयः इति काचित् संज्ञा तत्र प्रथमाध्यायस्य चतुर्थे पादे विद्यते. So in that particular section there is an upasarga samnya, there is a gati samnya, there is a karma pravachaniya samnya, bhinnaha samnyaha tatra santi. We will not go in the details, but karma pravachaniya is a specific type of term used only in the specific context. So तत्र धातूनां योगे एव तत्र कर्म प्रवचनीय संज्ञा भवति इति नास्ति, विशिष्टानां शब्दानां प्रयोगे विशिष्टानां शब्दानाम् उपस्थितौ तेषां सन्दर्भे परन्तु बहु विशिष्टेषु स्थलेषु कर्म प्रवचनीय संज्ञा इति भवति। अतः तत्र लक्षणेत्थं भूताख्यानभागवीप्सासु प्रतिपर्यनवः इति सूत्रेण प्रति इति शब्दस्य लक्षणम् इत्थं भूताख्यानं भाग वीप्सा इत्येतेषु विशिष्टेषु अर्थेषु कर्म प्रवचनीय संज्ञा भवति। Now we will not go in the details of each of these individual meanings. It is not there in your book and therefore not necessary for this particular discussion. परन्तु अत्र किं ज्ञातव्यं, यत्र कर्म प्रवचनीय रूपेण प्रति इत्यस्य प्रयोगः भवति तत्र कर्म प्रवचनीय युक्ते द्वितीया इति सूत्रेण तत्रापि तस्य द्वितीया विभक्तिः भवति। कानिचन विशिष्टानि उदाहरणानि सन्ति. So these are very specific examples. You have to limit yourselves to only these examples. You cannot create your own new examples on the fly because these meanings are very specific. So vruksham prati vidyut dyotate. The lightning gets attracted towards the tree. Lakshmi harim prati means Lakshmi is the bhaga, is the part of Hari. Bhaktaha Vishnum Prati means Bhaktasya Vishnum Prati Sadhu Bhavaha Asti. So very specific type of examples. Eteshu sarveshu udaharaneshu प्रति इत्यस्य कर्म प्रवचनीय रूपेण प्रयोगः भवति, तत्र तस्य द्वितीया विभक्तिः भवति। तस्य इत्युक्ते तत्र तस्य योगे द्वितीया विभक्तिः भवति। तत्र कर्म प्रवचनीय रूपेण भिन्नेन अपि एकेन सूत्रेण प्रतिप्रतिनिधिः प्रतिदानयोः इति सूत्रेण प्रतिशब्दस्य अन्येन अपि अनेन सूत्रेण कर्म प्रवचनीय संज्ञा भवति, तस्य योगे प्रतिनिधि प्रतिदाने च यस्मात् इति सूत्रेण पंचमी विभक्तिः भवति. So in one case when there is a karma pravachaniya samnya you get a dvitiya. In other case for the prati when there is a karma pravachaniya samnya you get panchami. One example Abhimanyuhu Arjunat prati, he surpasses Arjuna iti atra ashayah. So this we do not want to go in the details at this stage. The only takeaway message over here is that prati can be used in form of an upasarga. So that is bullet number 1. And prati can also be used in form of karma pravachaniya. That is bullet number 2. Idanim अस्माभिः सामान्यरूपेण वाक्ये प्रति इति शब्दः यथा प्रयुज्यते रामः गृहं प्रति गच्छति and so on, very well known and common usages of the word prati, रामस्य गृहं प्रति गमनम and so on. एतादृशेषु स्थलेषु, understand here it is not upasarga.
Ramah gruham pratigachati. That's not what we are saying. Pratigachati is different. Gruham pratigachati. That's different. So this is not an upasarga. So first method is ruled out. This is also not karma pravachaniya because it does not fit into that lakshana, itham bhutakhyana, and so on. So that second case is also ruled out. So atra prati ityasya उपसर्ग संज्ञा नास्ति कर्म प्रवचनीय संज्ञा अपि नास्ति तर्हि किमस्ति इति चेत् अत्र प्रति इत्यस्य उद्दिश्य इति अर्थे प्रयोगः कृतः अस्ति गृहं प्रति गच्छति इत्युक्ते गृहम् उद्दिश्य तत्र गमनक्रिया भवति इति आशयः गृहम् उद्दिश्य विद रिस्पेक्ट टू दैट ऑब्जेक्ट गमनक्रिया भवति इति आशयः अनेन प्रकारेण प्रति इत्यस्य त्रिभिः प्रकारैः प्रयोगः संभवति now the point is when you have the prayoga in the first mechanism the upasarga you have a specific vartikam abhitah paritah samaya nikashaah pratiyogeshu cha drishyate this vartikam gives the dvitiya when you use prati in form of karma pravachaniya the karma pravachaniya yukte dvitiya we actually have a sutram that gives the dvitiya परंतु यत्र भिन्नैः प्रकारैः इत्युक्ते उपसर्ग भिन्न रूपेण कर्म प्रवचनीय भिन्न रूपेण गृहं प्रतिगमनम् एंड सो ऑन एतादृशः यत्र प्रतीत्यस्य प्रयोगः उद्दिश्य इति रूपेण प्रयोगः भवति तत्र तस्य योगे द्वितीया कथं भवति so all our introductory books have this particular statement prati iti asti च द्वितीया तर्हि तत्र तस्य योगे द्वितीया कथं भवति वेर इज द सूत्रम् इन अष्टाध्यायी इति प्रश्ने कृते तादृशः कुत्रापि विशिष्टः निर्देशः न वर्तते you don't have a direct sutram you don't have a direct vartikam so the vaiyakarnas use an indirect technique to justify the dvitiya over here what they say कर्मणि द्वितीया इत्यत्र भाष्ये एकं वार्तिकं विद्यते उभसर्वतसो कार्याधिगुपर्यादिषु त्रिषु द्वितीयां रेडितां तेषु ततोऽन्यत्रापि दृश्यते इदं वार्तिकं तत्र भाष्ये विद्यते अस्य वार्तिकस्य कः अर्थः इति चेत् विशिष्टाः शब्दाः अत्र अस्मिन् वार्तिके दत्ताः सन्ति एतेषां योगे द्वितीया भवति इति तस्य वार्तिकस्य अर्थः कीदृशाः शब्दाः उभयतः सर्वतः धिक् adhi adhaha so he just gives a list ubhayataha sarvataha dhik upari trishu so upari adhi adhaha and so on आम्रेडित सम्यकाः शब्दाः don't worry about what it means परन्तु एतेषु सर्वेषु अपि सन्दर्भेषु द्वितीया विभक्तिः भवति and then towards the end he says ततः अन्यत्रापि दृश्यते some other words will also give a dvitiya or will also require a dvitiya on the corresponding related word so ubhayataha sarvataha dhik upari adhi adhaha आम्रेडित सम्यकाः शब्दाः तथा च अन्येऽपि केचन शब्दाः एतेषां योगे द्वितीया प्रयुज्यते इति अस्य श्लोकवार्तिकस्य आशयः सो दिस अन्यत्रापि दृश्यते इज लाइक अ बैकडोर द ग्रामेरियंस कैन यूज इट टू जस्टिफाई व्हाटएवर द्वितीया दे वांट सो अतः अस्मिन् वार्तिके उपस्थितेन अन्यत्रापि दृश्यते इति वाक्येन अत्र द्वितीया साधुत्वं प्राप्नोति so this is actually a very well known usage like this is probably much more used than the karma pravachaniya or than the upasarga but unfortunately there is no direct way to justify a dvitiya for this so we use this anyatrapi drishyate backdoor for justifying the dvitiya etadrishaha prati iti shabdasya उद्देश्य इत्यस्मिन् अर्थे बहवः प्रयोगाः सन्ति तदा याया त्रिपुं प्रति त्वयैकमीशं प्रतिसाधु भाषितं क्रुधद्रुहेर्षा सूयार्थानां यं प्रतिकोपः पाणिनि himself uses this क्रुधद्रुहेर्षा सूयार्थानां यं प्रतिकोपः so यं प्रतिकोपः तां प्रत्यभिव्यक्त मनोरथानां and तां प्रति अभिव्यक्त मनोरथानां so अनेकाः प्रयोगाः दृश्यन्ते
As I mentioned, this is like you teach in the introductory level of Sanskrit grammar. As soon as you start teaching Dvitiya, one of the first things that you say is prati asti, abhitaha asti, ubhayataha asti, sarvataha asti, paritaha asti. You take a Dvitiya. So out of that, when you have the prati, the way to justify this is to say अन्यत्रापि दृश्यते. So एतेषु सर्वेषु अपि उदाहरणेषु अनेनैव प्रकारेण साधुत्वं ज्ञाप्यते. अनेन प्रकारेण अत्र अस्मिन् पाठे प्रति इत्यस्य त्रिषु अर्थेषु प्रयोगः. प्रथमं तु उपसर्गरूपेण, तदनन्तरं कर्मप्रवचनीयरूपेण, अन्ते तु उद्दिश्यरूपेण. इत्युक्ते उपसर्ग कर्मप्रवचनीयाभ्यां भिन्नत्वेन प्रयोगः त्रिषु अपि स्थलेषु द्वितीया विभक्ति तद्योगे द्वितीया विभक्तिः प्रति इत्यस्य द्वितीया न, प्रति इस् अव्यय. सो तद् योगे द्वितीया विभक्तिः भवति इति सर्वम् अत्र अस्मिन् पाठे चर्चितं निर्दिष्टमस्ति. अत्रैव भवतां पुस्तके विद्यमानस्य एकपञ्चाशदधिकशततमस्य पाठस्य अध्ययनं समाप्तम्. अत्रैव कारकप्रकरणस्य अध्ययनम् अपि समाप्तम्.